प्रधानमन्त्रिणः नरेन्द्र मोदिनः संयुक्त राज्य अमेरिका यात्रायाः अद्य तृतीयं दिनम् अद्य संयुक्त राज्य अमेरिकायां निवसन्तं भारतीयं समुदायं सम्बोधयिष्यति प्रधानमन्त्रिणः उपराष्ट्रपति पदासीनया कमला हैरिस इत्यनया अथ विदेश मन्त्रिणा एंटनी ब्लिंकन इत्यनेन सह मेलनस्य कार्यक्रमः। प्रधानमंत्री द्वितीयवारं संयुक्त राज्य अमेरिकीय संसदं संबोधितवान्। होरावधिके प्रधानमंत्रिणः भाषणावधौ करतल ध्वनिना गुञ्जायमाना जाता तत्रत्या संसत्। संयुक्त राज्य अमेरिका संसदि मोदी मोदी नाम घोषः। मोदिना उक्तं यदा प्रवर्धते भारतं तदा वर्धते विश्वम्। प्रधानमंत्री मोदी राष्ट्रपतिः जो बाइडेन इत्येषः च द्विपक्षीय मेलनं कृतवन्तौ। नेतृभ्यां पारस्परिक संबंध धारढ्याय समीक्षणं जातम्। संयुक्त वार्ताहर सम्मेलनं संबोधयन् मोदी आतंकवाद विरुद्धं कार्याचरणार्थं स्वीय संकल्पं पुनरपि आमृडितवान्। प्रधानमन्त्रिणः सम्माने व्हाइट हाउस इत्यत्र रात्रिभोजस्य आयोजनं जातम्। प्रधानमन्त्री भव्यायोजनार्थं धन्यवादं अभिव्यक्तवान्। तेन उक्तं संयुक्त राज्य अमेरिका देशस्य सफलयात्रायां भारतवंशीयानाम् अस्ति महत्वपूर्णा भूमिका। भारतस्य G20 इत्येतस्य अध्यक्षतायां चतुर्दशः युवपरामर्शकार्यक्रमः Y20 इत्येषः अद्य बेङ्गलूरुनगरे आरभते। अपरत्र पटनानगरे श्रमसम्बन्धिसमूहस्य शिखरसम्मेलनस्य अद्य द्वितीयं दिनम्। अथ क्रीडावार्तासु बर्लिन नगरे जायमानायां विशिष्टायां ओलिम्पिक प्रतियोगितायां भारतीय क्रीडकानां अद्भुत प्रदर्शनम्। भारतम् अंकुशस्य सम्यक् प्रदर्शनवशात् गोल्फ क्रीडायां विजितवत् स्वर्णपदकद्वयम्। अपरत्र रणवीर राहुल रूपम् युगलमपि गोल्फ क्रीडायां विजितवत् स्वर्णपदकम्। अभिवादे, अहमस्मि नारायण दत्त मिश्रः, अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज वार्ता प्रसारणे। अथ विस्तृतीकृताः वार्ताः। प्रधानमन्त्रिणः नरेन्द्र मोदिनः संयुक्त राज्य अमेरिका यात्रायाः अद्य तृतीयं दिनम् अस्ति। तावत् सः अद्य संयुक्त राज्य अमेरिकायां निवसन्तं भारतीयं समुदायं सम्बोधयिष्यति। सममेव प्रधानमन्त्री अद्यैव उपराष्ट्रपति पदासीनया कमला हैरिस इत्येतया अथ विदेशमन्त्रिणा एंटनी ब्लिंकन इत्यनेन सह अपि मेलनं करिष्यति। इतः पूर्वं प्रधानमन्त्री नरेन्द्र मोदी द्वितीयवारं संयुक्त राज्य अमेरिकीय संसदं सम्बोधितवान्। इत्थं मोदी संयुक्त राज्य अमेरिकीय संसदं द्विवारं सम्बोधयन् भारतस्य प्रथमः प्रधानमन्त्री अभवत्। तत्र होरावधिके प्रधानमन्त्रिणः भाषणावधौ करतलध्वनिना संसत् गुञ्जायमाना जाता। संयुक्त राज्य अमेरिका संसदि प्रवेशावधौ प्रधानमन्त्रिणः भव्यं स्वागतं समाचरितम् अथ मोदी मोदी इति नाम घोषः अपि सञ्जातः। प्रधानमन्त्री स्वीय सम्बोधनावधौ संयुक्त राज्य अमेरिकायां भारतस्य लोकतान्त्रिक मूल्यानि पुनरेकवारं प्रशंसितवान्। सः उक्तवान् यत् गते दशके भारतेन द्रुतगत्या विकासः कृतः। अत्रान्तरे प्रधानमन्त्रिणा भारतस्य आंकिकीय क्रान्ति वित्तीय समावेशन विषये अपि संयुक्त राज्य अमेरिका संसत् विज्ञापिता। संयुक्त राज्य अमेरिकायाः मित्रतायै तदीय स्वागतार्थं च प्रधानमन्त्रिणा भारतीय जनता पक्षतः तेभ्यः धन्यवादः प्रदत्तः। प्रधानमन्त्री नवं भारतं शक्तं च भारतं विश्वाय प्रेरणा स्रोतस्त्वेन प्रतिपादितवान्। सः उक्तवान् यत् गतायां शताब्द्यां भारतस्य स्वतन्त्रता संग्रामः संघर्षः च जगत् कृते प्रेरणा स्रोतस्त्वेन वर्तत। साम्प्रतमपि भारतस्य विकासः जगत् सम्प्रेरयति। लास्ट सेंचुरी व्हेन इंडिया वन इट्स फ्रीडम इट इंस्पायर्ड
many other countries to free themselves from colonial rule. In this century, when India sets benchmark in growth, it will inspire many other countries to do the same. Our vision is Sabka Saath, Sabka Vikas, Sabka Vishwas, Sabka Prayas. प्रधानमंत्री मोदी अथ राष्ट्रपति जो बाइडेन इत्येषः द्विपक्षीयं संवादं कृतवन्तौ। नेतृद्वयेन भारत संयुक्त राज्य अमेरिका संबंधानां संपूर्णायाम विषयः समीक्षितः। अत्रांतरे द्वयोः देशयोः मध्ये सहभागितां इतोपि दृढयितुम् उपायेषु चर्चा अपि जाता। प्रधानमन्त्रिणः नरेन्द्र मोदिनः सम्माने व्हाइट हाउस इत्यत्र रात्रिभोजस्य आयोजनं जातम्, यदि राष्ट्रपतिना जो बाइडेन इत्येतस्य अथ प्रथम महिला डॉक्टर जिल बाइडेन इत्येतस्याः पक्षतः आयोजितम् आसीत्। ध्येयास्पदमस्ति यत् रात्रिभोजे स्थूलान्नाधारितानि व्यञ्जनानि सविशेषं समाहितानि आसन्। तत्र रात्रिभोजे भारतस्य प्रसिद्धः उद्योगपतिः मुकेशः अंबानी, तत्पत्नी नीता अंबानी, आनन्दः महेन्द्रा, इंदिरा नूई इत्येते अथ संयुक्त राज्य अमेरिकीय सांसदाः, खेल कलोद्योग जगता सम्बद्धाः अनेके गणमान्याः सम्मिलिताः अभवन्। प्रधानमंत्री पुनरपि उक्तवान् यत् G20 इत्येतस्य अध्यक्षताक्रमे भारतं ग्लोबल साउथ इत्येतदर्थं यत्किमपि आवश्यकम् अस्ति तदर्थं आह्वानं कुर्वाणम् अस्ति। अपरत्र एका धरित्री एकः कुटुम्बः एकं च भविष्यत् इत्येतस्मिन् मन्त्रविशेषे अपि प्राबल्यं प्रदीयमानम् अस्ति। भारत की G20 की अध्यक्षता में हम वन अर्थ वन फैमिली वन फ्यूचर उस पर बल दे रहे हैं, ग्लोबल साउथ की प्राथमिकताओं को आवाज दे रहे हैं। मैं राष्ट्रपति बाइडेन का धन्यवाद करता हूं कि उन्होंने अफ्रीका को G20 का पूर्ण सदस्य बनाने के मेरे प्रस्ताव पर समर्थन जताया है। अपरत्र प्रधानमंत्री स्वीय वक्तव्य क्रमे भारतीय लोकतांत्रिक मूल्यानां तदीय व्यवस्थायाः विषये च अवदत् यत् भारते सर्व नागरिकेभ्यः विना भेदभावं योजनानां कार्यान्वयनं क्रियते। संयुक्तराज्य अमेरिकीयः राष्ट्रपतिः जो बाइडेन इत्येषः उक्तवान् यत् भारतस्य G20 इत्येतदध्यक्षतया सह वयं सतत विकासं स्वीय सूच्यां केन्द्रीयस्थानं प्रदातुं सन्नद्धाः। This year, under India's leadership of the G20, we're putting sustainable development at the center of the agenda. We're delivering meaningful action on low and middle-income nations, including multilateral development bank reform, debt relief, and building resilient and equitable health systems. एतदतिरिच्य राष्ट्रपतिः जो बाइडेन इत्येषः क्वाड यात्रावधौ चर्चां कृत्वा I2U2 इत्येतस्य समूहस्य विषये अपि विज्ञापितवान्। संयुक्तराज्य अमेरिकीयः राष्ट्रपतिः जो बाइडेन इत्येषः संयुक्तराज्य अमेरिकायां जनानां कृते यात्रा सौविध्यार्थं 25,000+ छात्रेभ्यः विदेशगमनानुमतिपत्र प्रदानाय अथ नूतन वाणिज्य दूतावासोद्घाटनाय सविस्तरं प्रतिपादितवान्। भारत संयुक्त राज्य अमेरिका मध्ये आर्थिक संबंधेषु राष्ट्रपतिः जो बाइडेन इत्येषः उक्तवान् यत् द्वयोः देशयोः मध्ये आर्थिक संबंधाः द्रुतगत्या समेधमानाः सन्ति अथ वाणिज्य क्षेत्रं साम्प्रतं द्विगुणितं सञ्जातम्।
केन्द्रीय गृहमन्त्री अमित शाह अद्य प्रभृति जम्मू कश्मीरस्य द्विदिवसीय यात्रायाम् अस्ति। एतस्मिन् काले सः जम्मू श्रीनगरयोः अनेकेषु विकास कार्यक्रमेषु सम्मिलितः भविष्यति। गृहमन्त्री भारतीय जनसंघस्य संस्थापकस्य श्यामा प्रसाद मुखर्जी इत्येतस्य प्रतिमाम् उद्दिश्य जम्मू नगरस्य भाजपा कार्यालये पुष्पश्रद्धाञ्जलिम् अर्पयिष्यति। तदनन्तरम् अमित शाह भगवती नगरे केन्द्रीय न्यायिक विज्ञान प्रयोगशालायाः अथ च विभिन्न विकास योजनानां उद्घाटन पुरस्सरं शिलान्यासं करिष्यति। गृहमन्त्री अपराह्नकाले श्रीनगरं प्रति यास्यति। श्रीनगरे संस्कृति मन्त्रालयेन आयोजिते वितस्ता महोत्सवे सः तत्र भागं गृह्णीयात्। अमित शाहः श्रीनगरस्य राजभवने सुरक्षा समीक्षोपवेशनं करिष्यति। जून मासस्य 24तम दिनाङ्कस्य प्रातः गृहमन्त्री श्रीनगरस्य प्रतापोद्याने यज्ञस्तम्भस्य अपि शिलान्यासं करिष्यति। गृहमन्त्रिणः एतद् यात्राक्रमे अमरनाथयात्रायाः सन्नद्धतायाः सुरक्षास्थितेः च विषये अपि समुपवेशनं सम्भाव्यते। भारतस्य G20 इत्येतस्य अध्यक्षतायां 14 युवपरामर्श कार्यक्रमः Y20 इत्येषः अद्य बेंगलुरुनगरे आरभ्यते। द्विदिनात्मकस्य कार्यक्रमस्य आयोजनं राष्ट्रिय मानसिक स्वास्थ्य संस्थानं निमहंस इत्येतत् अथ केन्द्रीय युव कार्यक्रम मन्त्रालयः करिष्यति। G20 इत्येतत् समूह सदस्य देशेभ्यः आमन्त्रित देशेभ्यः 20 अधिकाः प्रतिनिधयः एतस्मिन् भागं गृह्णन्ति। परामर्शसत्रस्य विषयः स्वास्थ्यं, कल्याणं, क्रीडा च इति अस्ति। सत्रावधौ युवनेतारः, नीतिनिर्मातारः, विशेषज्ञाः, हितधारकाः च युवजनानां विषये विविधपक्षान् आश्रित्य विचारं करिष्यन्ति। महत्वपूर्णविषयेषु च परस्परं विचारविनिमयम् अपि ते करिष्यन्ति। एतेषु विषयेषु युवशक्तीकरणं, कल्याणं, स्वास्थ्यसेवा, पोषणं, योगः, मादकद्रव्याणां दुरुपयोगः, मार्ग आहतानाम् उपचारः इत्यादयः सम्मिलिताः सन्ति। प्रतिनिधिमण्डलं बेंगलुरुनगरस्य पर्यटनस्थलानि अपि गमिष्यति। कर्णाटकसंस्कृतेः स्वरूपं च समीपतः ते द्रक्ष्यन्ति। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।